ओंकारबिंदुसंयुक्तं नित्यं ध्यायन्ति योगिनः कामदं मोक्षदं तुभ्यम् ओंकाराय नमो नमः। गुरुब्रह्मा गुरुर्विष्णु गुरुदेव महेश्वरः गुरुसाक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। मन्नाथ श्रीजगन्नाथ मद्गुरु श्रीजगद्गुरु मदात्मा सर्वभूतात्मा तस्मै श्रीगुरवे नमः। ध्यानमूलं गुरोर्मूर्ति पूजामूलं गुरोर्पदं मन्त्रमूलं गुरोर्वाक्यं मोक्षमूलं गुरोर्कृपा। मन्नाथ श्रीजगन्नाथ मद्गुरु श्रीजगद्गुरु मदात्मा सर्वभूतात्मा तस्मै श्रीगुरवे नमः। जंदारु ब्रह्ममूर्ति प्रणवतनुधरं सर्ववेदान्तसारं भक्तानां कल्पवृक्ष भवजलतरणी सर्वतत्त्वानुतत्त्वं योगिनां हंसतत्त्वं हरिहरनमिदं श्रीपति वैष्णवानां शैवानां भैरवश्च पशुपति परमशक्तितत्त्वं च शाक्तं बौद्धानां बुद्धसाक्षात् ऋषभजतिवर जैनसिद्धान्तसारं तं देव पातु नित्यं कलिकलुषहरं नीलशैलाधिनाथम्। अथ श्रीमद्भागवत प्रथमस्कन्ध द्वितीयोऽध्याय। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरये। मूकं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। निगमकल्पतरोर्गलितं फलं सुखमुखादमृतं द्रवसंयुतं पिबतं भागवतं रसमालयं मुहुरहो रसिका भुवि भावुकाः। व्यास उवाच इति सम्प्रश्नसङ्घृष्टो विप्राणां रोमहर्षणि प्रतिपूज्य वचस्तेषां प्रवक्तुम् उपचक्रमे। सुत उवाच जं प्रव्रजन्तम् अनुपेतम् अपेतकृत्यं द्वैपायनो विरहकातराजुआव पुत्रेति तन्मयतया तरवैविनेदु तं सर्वभूतहृदयं मुनिमानतोऽस्मि। जस्वानुभावम् अखिलश्रुतिं सारमेकम् अध्यात्मदीपम् अतिथितीर्थतां तमोन्धं संसारिणां करुणयो पुराणगुह्यं तं व्याससूनुमुपयामि गुरुं मुनीनाम्। नारायणं नमस्कृत्यं नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरये।
मुनय साधु पृष्ठोऽहं भवद्भिर्लोकमङ्गलम् यत्कृतः कृष्णसम्प्रश्नो येनात्मा सुप्रसीदति स वै पुंसां परो धर्मो जतो भक्तिरधोक्ष्यजे अहैतुक्य प्रतिहता जयात्मा सम्प्रसीदति वासुदेवे भगवति भक्तियोगः प्रयोजितः जनयत्याशु वैराग्यं ज्ञानं च दत्तहैतुकम् धर्मः स्वनुष्ठितं पुंसां विश्वक्सेन कथासुज नोत्पादयेत् यदि रतिं श्रम एव हि केवलम् धर्मस्य ह्यापवर्गस्य नार्थोत्थायोपकल्पते नार्थस्य धर्मैकान्तस्य कामो लाभाय हि स्मृतः कामस्य निन्द्रियप्रीतिर्लाभो जीवेत यावता जीवस्य तत्त्वजिज्ञासा नार्थो जस्ते च कर्मभिः वदन्ति तत्त्ववित्तत्वं यज्ञानमद्वयं ब्रह्मेति परमात्मेति भगवानिति शब्दते तश्रद्धानां मुनयो ज्ञानवैराग्ययुक्तया पश्यन्त्यात्मनि चात्मानं भक्त्या श्रुतगृहीतया अतिः पुंभिर्द्विजश्रेष्ठा वर्णाश्रमविभागण स्वनुष्ठितस्य धर्मस्य संसिद्धिहरितोषणम् तस्मात् एकेन मनसा भगवान् सात्वतां पति श्रोतव्यः कीर्तव्यश्च ध्येयः पूज्यश्च नित्यदा यदनुध्यासिना युक्ता कर्मग्रन्थि निबन्धनं छिन्दन्ति कोविदास्तस्य को न कुर्यात् कथारतिम् शुश्रूषो शब्दधानस्य वासुदेव कथारुचि सन्महत् सेवया विप्राः पुण्यतीर्थनिसेवनात् शृण्वतां स्वकथां कृष्ण पुण्यश्रवणकीर्तन हृद्यन्तस्थो अभद्राणि विधुनोति सुहृत्सताम् नष्टप्रायेषु भद्रेषु नित्यं भागवतसेवया भगवत् अत्युत्तमश्लोके भक्तिर्भवति निष्ठिकी तदा रजतमो भावः कामलोभादश्चदे चेत एतैरनाविद्धं शीतं सत्त्वे प्रसीदति एवं प्रसन्नमनसो भगवद्भक्तियोगतः भगवत्तत्त्वविज्ञानं मुक्तसङ्गस्य जायते भिद्यते हृदयग्रन्थि छिद्यन्ते सर्वसंशया क्षीयन्ते तस्य कर्माणि दृष्टो एवात्मनेश्वरे अतो वै कवयो नित्यं भक्तिं परमया मुदा वासुदेवे भगवती कुर्वन्त्यात्मप्रसादनीं सत्त्वं रजतम इति प्रकृतेर्गुणास्तैर्युक्तः परः पुरुषः एक इहाश्च दत्ते स्थित्यादये हरिविरञ्चि हरेति संज्ञा श्रेयांसि तत्र खलु सप्ततनुर्नृणास्युः पार्थिवा तरुणो धूम स्तमास्मत् अग्निस्त्रमेयस्त्रयमय तमस्तु रजस्तस्मात् सत्त्वं यत् ब्रह्मदर्शनम् भेदिरे मुनयोऽथाग्रे भगवन्तं मधोक्षजं सत्त्वं विशुद्धं क्षेमाय कल्पन्ते जेनुतान्य मुमुक्षवो घोररूपान् हित्वा भूतपतिनथ नारायण कलाः सन्ता भजन्ति जनसूयव
रजस्तमप्रकृतयः समशीला भजन्ति वै पितृभूत प्रदेशादीन् श्रयिष्यज्य प्रदेशवः वासुदेव पराजवेद वासुदेव परामखा वासुदेव पराजोगा वासुदेव पराक्रिया वासुदेव परं ज्ञानं वासुदेव परं तपः वासुदेव परो धर्मो वासुदेव परा गतिः स एवेदं ससर्जाग्रे भगवानात्ममायया सत्रूपया चासौ गुणमया गुणो विभु त्वया विलसितेष्वेषु गुणेषु गुणवानिव अन्तः प्रविष्टो भाति विज्ञानेन विजृम्भितः यथा ह्यवहिते वह्निर्दारुष्वेक स्वजोनुषु नानेव भाति विश्वात्मा भूतेषु च तथा पुमान् असौ गुणमयैर्भावैर्भूतसूक्ष्मेन्द्रियात्मभिः स्वनिर्मितेषु निर्विष्टो भुङ्क्ते भूतेषु तद्गुणान् भावयतेष सत्त्वेन लोकान् वै लोकभावन लीलावतारानुरोतो देव तिर्यं नरादिषु इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे नैमिषयोपाख्याने द्वितीयोऽध्यायः भीमस्यापि भङ्गो मुनेः अपि मतिभ्रमं यदि शुद्धम् अशुद्धं वा मम दोषो न विद्यते।